सूनुतम् साकमेकेन कर्मणा शुचिन्नुस्तोमन्नवजातमध्येन्द्राग्निवृत्रहण जुषेथा उभाहि वागुं सुहवाजो हविमिता वाजगुं सद्य उशते धेष्ठा वयमुत्वा पथस्पतेन धन्न वाजसातये धिये पूषन्न युज्महि पथस्पथः परिपतिं वचस्या कामेन कृतो अभ्याननर्कम् स नो रासच्छुरुधश्चन्द्राग्राधियं धियगुंसेषधादि प्रपूषा क्षेत्रस्य पतिना वयगुं हितेनेव जयामसि गामश्वं पोषयित्वा स नो मृडातीदृशे क्षेत्रस्य पते मधुमन्तमूर्मिं धेनुरिवपयो अस्मासु धुक्ष्वा मधुश्च्युतं घृतमिव सुपूतमृतस्य नः पतयो मृडयन्तु अग्नेन यसुपथाराये अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान् तेन न उक्तिं विधेम आदेवानामपि पन्थामगन्मयच्छक्रवामततनु प्रवोढुम् अग्निर्विद्वान् स यजात्सेदुहोतासो अध्वरान् स ऋतून् कल्पयाति यद्वाहिष्ठं तदग्नये बृहदर्च विभावसो महिषीवत्वद्रयिस्त्वद्वाजा उदीरते अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवतोकायतनयाय शय्योः त्वमग्ने व्रतपासि देव अमर्त्येष्वा त्वं यज्ञेष्वीड्यः यद्वो वयं प्रमिनाम व्रतानि विदुषान् देवा अविदुष्टरासः अग्निष्टद्विश्वमापृणाति विद्वान् येभिर्देवागुं ऋतुभिः कल्पयाति वक्ष्यन्ति वेदिद्वक्ष्यन्ति एव वक्ष्यन्ति वेदागानि गन्ति गनि गन्त्येद्वक्ष्यन्ति एव वक्ष्यन्ति वेदागानि गन्ति वक्ष्यन्ति वेति वक्ष्यन्ति इव इदागानि गन्ति गनि गन्त्येदिदागानि गन्ति कर्णं कर्णं गनि गन्त्येदिदागानि गन्ति कर्णम् आगानि गन्ति गनि गन्ति कर्णं कर्णं गनि गन्ति कर्णं प्रियं प्रियं कर्णं गनि गन्ति कर्णं प्रियं कर्णं प्रियं प्रियं कर्णं कर्णं प्रियं सखायं सखायं प्रियं कर्णं कर्णं प्रियं सखायं प्रियं सखायं सखायं प्रियं प्रियं सखायं परिषस्वजान परिषस्वजान सखायं प्रियं प्रियं सखायं परिषस्वजान सखायं परिषस्वजान परिषस्वजान सखायं सखायं परिषस्वजान
परिसस्वजानेति परिसस्वजाना योषे वशिंक्ते शिंक्ते योषे वशिंक्ते विताता विताता शिंक्ते योषे वशिंक्ते विताता योषे वेति योषा इव शिंक्ते विताता विताता शिंक्ते शिंक्ते वितता यधि विताता शिंक्ते शिंक्ते वितताधि वितताध्यधि विताता वितताधि धन्वन् धन्वन्नधि विताता वितताधि धन्वन् वितते दिविताता अधिधन्वन् धन्वन्नध्यधि धन्वन् ज्या ज्या धन्वन्नध्यधि धन्वन् ज्या धन्वन् ज्या ज्या धन्वन् धन्वन् ज्या इयमियं ज्या धन्वन् धन्वन् ज्या इयं ज्या इयमियं ज्या ज्या इयं समाने समान इयं ज्या ज्या इयं समाने इयं समाने समान इयमियं समाने पारयन्ति पारयन्ति समान इयमियं समाने पारयन्ति समाने पारयन्ति पारयन्ति समाने समाने पारयन्ति पारयन्तीति पारयन्ति ते आचरन्ति आचरन्ति ते आचरन्ति समाने वाचरन्ति ते आचरन्ति समाने वा ते इति ते आचरन्ति समाने वाचरन्ति आचरन्ति समाने वयोषा योषा समाने वाचरन्ति आचरन्ति समाने वयोषा समाने वयोषा योषा समाने वयोषा माते वयोषा समाने वयोषा माते वा समाने वेति समाना इव योषा माते वयोषा योषा माते वा पुत्रं माते वयोषा योषा माते वा पुत्रं योषे वेति योषा इव माते वा पुत्रं माते वा पुत्रं बिभृतां पुत्रं माते वा पुत्रं बिभृतां माते वेति माता इव पुत्रं बिभृतां पुत्रं बिभृतामुपस्था उपस्थे बिभृतां पुत्रं बिभृतामुपस्थे बिभृतामुपस्था उपस्थे बिभृतामुपस्थे उपस्थ इत्युपस्थे अपशत्रून् शत्रूनपशत्रून् विद्यतां शत्रूनपशत्रून् विद्यतां शत्रून् विद्यतां शत्रून् विद्यतां संविधाने विद्यतां शत्रून् विद्यतां संविधाने विद्यतां संविधाने विद्यतां संविधाने आर्त्री संविधाने विद्यतां संविधाने आर्त्री संविधाने आर्त्री संविधाने आर्त्री इमे आर्त्री संविधाने आर्त्री इमे संविधाने इति संविधाने आर्त्री
इमे आर्त्रे आर्त्रे इमे विस्फुरन्ति विस्फुरन्ति इमे आर्त्रे आर्त्रे इमे विस्फुरन्ति आर्त्रे इत्यार्त्रे इमे विस्फुरन्ति विस्फुरन्ति इमे इमे विस्फुरन्ति अमित्रान् अमित्रान् विस्फुरन्ति इमे इमे विस्फुरन्ति अमित्रान् इमे इति मे विस्फुरन्ति अमित्रान् अमित्रान् विस्फुरन्ति विस्फुरन्ति अमित्रान् विस्फुरन्ति इति विस्फुरन्ति अमित्रानित्यमित्रान् नवो नवो भवति भवति नवो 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 भवति जायमानो जायमानो भवति नवो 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 भवति जायमानः नवो नव इति नवः नवः भवति जायमानो जायमानो भवति भवति जायमानोऽह्नामह्नः जायमानो भवति भवति जायमानोऽह्नः जायमानोऽह्नामह्नः जायमानो जायमानोऽह्नः केतुः केतुरह्नः जायमानो जायमानोऽह्नः केतुः अन्धां केतुः केतुरह्नमह्नः केतुरुषसा मुषसा केतुरह्नमह्नः केतुरुषसा केतुरुषसा मुषसा केतुः केतुरुषसा मेत्येत्युषसा केतुः केतुरुषसा मेति उषसा मेत्येत्युषसा मुषसा मेत्यग्रमग्रामेत्युषसा मुषसा मेत्यग्रम् येत्यग्रमग्रामेत्येत्यग्रम् अग्रमित्यग्रम् भागं देवेभ्यो देवेभ्यो भागं भागं देवेभ्यो विविदेवेभ्यो भागं भागं देवेभ्यो देवेभ्यो विविदेवेभ्यो देवेभ्यो विदधाति दधाति विदेवेभ्यो देवेभ्यो विदधाति विदधाति दधाति विविदधात्यायन् नायं दधाति विविदधात्यायन् दधात्यायन् नायं दधाति दधात्यायन् प्रप्रायन् दधाति दधात्यायन् आयन् प्रप्रायन् नायन् प्रचन्द्रमाश्चन्द्रमाः प्रायन् नायन् प्रचन्द्रमाः प्रचायन्नित्यायन् प्रचन्द्रमाश्चन्द्रमा प्रप्रचन्द्रमा स्थिरते तिरते चन्द्रमा प्रप्रचन्द्रमा स्थिरते चन्द्रमा स्थिरते तिरते चन्द्रमा चन्द्रमा स्थिरते दीर्घं दीर्घं तिरते चन्द्रमा चन्द्रमा स्थिरते दीर्घं तिरते दीर्घं दीर्घं तिरते तिरते दीर्घमायुरायुर्दीर्घं तिरते तिरते दीर्घमायुः दीर्घमायुरायुर्दीर्घं दीर्घमायुः आयुरित्यायुः श्रियमेवावरुन्धे शीते वाते पुनन्निवेत्याः क्षेमो वैराष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे फाल्गुणे मासि पूर्णायाम् उत्तरक्षेन्दुवासरे गोविन्दराजो भगवान् प्रादुराशीत्
श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమి ఇంట నలరూపమ్మ. అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ తమి ఇంట నలరూపమ్మ. ఓయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాచారమ్మ.
కదలి నవ్వుగా నడవరు గయ్యాలి శ్రీపాద తాకు కాంతలల పయ్యద చెరకు జారి పారపు గుప్పల మీద పయ్యద చెరకు జారి పారపు గుప్పల మీద అయ్యో చమరించి మాయమ్మకు నిన్నోరు అయ్యో
వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పనతి చెల్లంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పనతి చెల్లంగ వచ్చెను అలమేలు మంగ బంగారు చేదివిటీలు పూని శృంగారవతులు దేవేలు రాగా బంగారు చేదివిటీలు పూని శృంగారవతులు దేవేలు రాగా రంగైన వించ మరలు వేద మాంగల్యలీలా సొంపగ జవరాలు మాంగల్యలీలా సొంపగ జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల గడియాల పనతి చెల్లంగ వచ్చెను అలమేలు మంగ పలుకుల తేనియలుక పలుకుల తేనియలుక పలుకుల తేనియలుక చెంత చిలుకలు కనకల పలుక పలుకుల తేనియలుక చెంత చిలుకలు కనకల పలుక రవల గెలుకు పావల ముత్తుగులు కమేటి కలికి చూపుల మొనల తలుకని చింత వచ్చెను అలమేలు మంగ ఈ పచ్చల గడియాల పనతి చెల్లంగ వచ్చెను అలమేలు మంగ రంపాది సతులెల్ల చేరే రంపాది సతులెల్ల చేరే ఎదుట గంభీర గతులను మీరా రంపాది సతులెల్ల చేరే ఎదుట గంభీర గతులను మీరా నటన రంపములను మేలు కోరే కొలువ అంబోజాక్షుడౌ వెంకటేశమయ్యారి అంబోజాక్షుడౌ వెంకటేశమయ్యారి వచ్చెను అలమేలు మంగ ఈ పచ్చల గడియాల పనతి చెల్లంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ గోవింద